कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथाश्रुतम् अथ प्रथमोत्सवः सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया तरोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीनमभिवाद्यं महामतिं कथामृतरसास्वादः कुशलः शौनको ब्रवीत्। शौनकुवाच अज्ञानध्वान्तविध्वंसकोटिसूर्यसमप्रभ सूताख्यायि कथासारं मम कर्णरसायनं भक्तिज्ञानविरागात्तो विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवे कृते कथं ये घोरे कलौ प्रायो जीवश्चासुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणं श्रेयसां यद्भवेत् श्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं सस्वत्साधनं तत्त्वताधुना चिन्तामणिलोकसुखं सुरद्रोः स्वर्गसम्पदं प्रयच्छते गुरुप्रीतो वैकुण्ठं योगी दुर्लभं। सुतुवाच प्रीतिः शौनकचित्ते ते यतो वच्मि विचारे च सर्वसिद्धान्तनिष्कन्नं संसारभयनाशनं भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानतया शृणु। कालव्यालमुखग्रासत्रासनिर्णासहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितम् एतस्मात् परं किञ्चिन्मनः शुद्धेन विद्यते जन्मान्तरे भवेत् पुण्यं तथा भागवतं लभेत्। परीक्षिते कथां वक्तु सभायां संस्थिते शुके सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन् शुकं नत्वा वदन् सर्वे स्वकार्यकुशलासुरा कथा सुधां प्रयच्छ गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधाराज्ञा प्रपीयतां प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतं। क्व कथा क्व सुधा क्व कथा लोके क्व काच क्व मणिर्महान् ब्रह्मधरातो विचारी एवं तथा देवाञ्जहास भक्तांस्तांश्च विज्ञाय अभक्तांस्तांश्च विज्ञाय न ददौ स कथामृतं श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा। राज्ञो मोक्षं तथा वीक्ष्य पुराधातापि विस्मितः सत्यलोके तुलां बद्ध्वा तोलयत्साधनन्यजः लघुन्यन्यानि जातानि गौरवेण इदं महत् तदा ऋषिगणा सर्वे विस्मयं परमं ययुः। मिलिरे भगवद्रूपं शास्त्रं श्री भागवतं कलौ पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकं सप्ताहेन श्रुतं चैतत् सर्वथा मुक्तिदायकं शनकाद्यै पूर्वाप्रोक्तं नारदाय दयापरे यद्यपि ब्रह्मसम्बन्धात् श्रोतुमे तत्सुरर्षिया सप्ताहश्रवणविधे कुमारस्तस्य भाषितः। शौनकुवाच लोकविग्रहमुक्तस्य नारदस्यास्थिरस्य च विधिश्रवे कुतः प्रीतिसंयोगः कुत्र तैः सह। श्रुत्वाच एतत्ते कीर्तिष्यामि भक्तियुक्तं कथानकं सुखेन मम यत्प्रोक्तं रहस्यं विचारे च। एकदा हि विशालायां चत्वार ऋषिशोमला सत्संगार्थं समाजाता तदृशुस्तत्र नारदं कुमारा ऊचुः कथं ब्रह्मन्दीनमुखः कुतश्चिन्तातुरो भवान् तरितं गम्यते कुत्र कुतश्चागमनं तव इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः तवेदमुक्तसङ्गस्य नोचितं वद कारणं। नारदुवाच अहं तु पृथिवी यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनं एवमादिष्तीर्थेषु ब्रह्माण्ड इतस्ततः नापश्यं कुत्रचित् शर्म मनसन्तोषकारकं कलिनाधर्ममित्रेण धैर्यं बाधिताधुना सत्यं नास्ति तपः सचं दयादानं न विद्यते उदरं भरिणो जीवा वाराकाकूटभासिणः मंदाः सुमन्दमतयो मन्दभाग्या युपद्रुता पाखण्डनिरता सन्तो विरक्ता सपरिग्रह तरुणे प्रभुता गेः श्यालको बुद्धिदायकः कन्या विक्रयणो लोभात् दम्पती नाम च कल्कनम् आश्रमा यौनैरुद्धास्तीर्थानि सरितस्तथा देवतायतनान्यत्र दुष्टैर्नष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्यो नरः कलिदा वा नलेनाद्य साधनं भस्मतां गतम् अट्टशूला जनपदाः शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाभिः एवं पश्यन् कलेर्दोषान् पर्यटन् नवनिमहं जाम्नुं तट्मापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वरा एका तु तरुणी तत्र निखन्ना खिन्न मानसा वृद्धौ तौ पतितौ पार्श्वे निःश्वसन्तावचेतनौ शुश्रूषन्ते प्रबोधन्ते रुदति च तयो पुरः वसतिषु निरीक्षन्ते रक्षितारं निजं वपुः विद्यमाना सतस्त्रेभिर्बुद्धिमाना मुहुर्मुहुः दृष्ट्वा दूराद्गतः सोऽहं कौतुकेन तदन्तिकं मां दृष्ट्वा चोत्थिता बाला विबला चाब्रवीद्वचः बालोवाच भो भो साधो क्षणं तिष्ठ मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा गहरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेत् भूरिः भवतो दर्शनं तदा। नारदुवाच काशितं का विमोचे मा नार्यका पद्मलोचना वद्देवी सविस्तारं स्वस्य दुःखस्य कारणं बालोर्वाच अहं भक्तिरिति ख्याता इमो मे तनयौ मतौ ज्ञानवैराग्यना मानो कालयोगेन जर्जरौ गङ्गाद्या सरितश्चेमा मत्सेवार्थं समागता तथापि च न मे श्रेयः सेविताया सुरैरपि इदानीं शृणुमद्वार्तां सच्चित्तस्त्वं तपोधन वार्ता मे वितताप्यस्ति तां श्रुत्वा सुखमावह उत्पन्ना द्रविडे साहं वृद्धिं कर्णाटके गता क्वचिन् महाराष्ट्रे गुर्जरे जीर्णतां गता तत्र घोरकलैर्योगात् पाखण्डे खण्डिताङ्गका
दुर्बलाहं चिरं जाता पुत्राभ्यां समन्दतां वृन्दावनं पुनः प्राप्य नवीनैव स्वरूपिणे जाताहं ज्योति सम्यक् पृष्ठरूपा तु साम्प्रतम् इमौ तु सहितावत्र सुतौ मे क्लिश्य तत्समात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरठत्वं समाजातौ तेन दुःखेन दुःखिता साहं तु तरुणी कस्मात् सुतौ वृद्धा विमौ कुतः त्रयाणां सहचारित्वाद् द्वैपरीत्यं कुतः स्थितं घट्टे जरठा माता तरुणोत्तनयाविति अतः शोचामि चात्मानं विस्मयाविष्टमानसा वदयोगनिधे धीमन् कारणं चात्र किं भवेत् नारदुवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत्त्वानघे न विषादस्त्वया कार्यो हरिः शन्ते करिष्यति सुतुवाच क्षरमात्रेण तज्ञात्वा वाक्यमुचे मुनीश्वरः नारदुवाच शृण्वस्वा बाले युगोऽयं दारुणः कलिः तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जना अघासुराजन्ते साठ्य दुष्कर्मकारिणः ये सन्तो विषीदन्ति प्रहृष्यन्ति ह्य साधव दत्ते धैर्यं तु यो धीमांसधीर पण्डितोऽथवा अस्पृश्यान्नवलोक्येयं शेषभारकरीधरा वर्षे वर्षे क्रमाज्जाता मङ्गलं नापि दृश्यते न त्वामपि सुतैः शाकं कोऽपि पश्यति साम्प्रतम् उपेक्षिता नुरागान्धैर्जर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणीन्वा धन्यं वृन्दावनं तेन भक्तिर्नृत्यति यत्र च अत्रेमौ ग्राहका भावान्नज्जरामपि मुञ्चतः किंचिदात्मसुखेनेह प्रसुप्तिर्मन्यते नयो भक्तिर्वाच कथं परीक्षिता राज्ञा स्थापितो ह्यशुचिः कलिः प्रभृते तु कलौ सर्वः सारः कुत्र गतो महान् करुणा परिणहरिणाप्यधर्मः कथमिक्षते इमं मे संशयं छिन्धिन् त्वद्वाचा सुखितास्म्यहं नारदवाच यदि पृष्टस्त्वया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कश्मलं ते गमिष्यति यदा मुकुन्दो भगवान् क्ष्मां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टो दिग्विजयराज्ञादीनवत्सराणां गतः न मया मारणीयोऽयं सारङ्ग इव सारभुक् यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् कलौ केशवकीर्तनात् एकाकारं कलिं दृष्ट्वा वत्सारनीरसं विष्णुरात् स्थापितवान् कलिजानां सुखाय च कुकर्माचरणात् सारः सर्वतो निर्गतोऽधुना पदार्था संस्थिता भूमौ बीजहीनास्तुषा यथा विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता कर्णलोभेन कथा सारस्ततो गतः अत्युग्र भूरिकर्माणो नास्तिकारौरवाजना तेऽपि तिष्ठन्ति तीर्थेषु तीर्थस्थारस्ततो गतः कामक्रोधं महालोभस्तृष्णा व्याकुलचेतसः तेऽपि तिष्ठन्ति तपसि तपसारस्ततो गतः मनसश्चा जयाल्लोभात् दम्भात् पाखण्डसंश्रयात् शास्त्रानभ्यसनाच्चैव ध्यानयोगफलं गतं पण्डितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्षा अदक्षा मुक्तिसाधने न हि वैष्णवता कुत्र संप्रदाय पुरःसरा एवं प्रलयतां प्राप्तो वस्तुसारस्थले स्थले अयं तु युगधर्मे हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्ष स ते निकटे स्थितः सुतुवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूयः श्रूयतां तच्च शौनकः भक्तिर्वाच सुरर्षे त्वं हि धन्योऽसि मद्भाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परं जयति जगति मायां यस्य कायादवस्ते वचनरचनमेकं केवलं च कलय्य ध्रुवपदमपि जातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। जय जय श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये भक्ति नारद समागमो नाम प्रथमोत्सवः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। अथ द्वितीयोत्सवः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। नारद उवाच वृथा खेदयसे बाले अहो चिन्तातुरा कथं श्रीकृष्णचरणाम्भोजं स्मर दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकश्मलात् पालिता गोपसुन्दर्यः स कृष्णः क्वापि नो गतः। त्वं तु भक्तिः प्रिया तस्य सततं प्राणतोऽधिका त्वया हूतस्तु भगवान् जातिनि च गृहेष्वपि। सत्यादित्रयुगे बोध वैराग्यो मुक्तिसाधको कलौ तु केवला भक्तिर्ब्रह्मसायुज्यकारिणी इति निश्चिन्त्य चिद्रूपः सद्रूपां त्वां ससर्जः परमानन्दचिन्मूर्ते सुन्दरे कृष्णवल्लभां। बद्ध्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा त्वां तदा ज्ञापयत् कृष्णो मद्भक्तान् पोषयेति च। अङ्गीकृतं त्वया तद्वै प्रसन्नो भूद्धरिस्तदा मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ। पोषणं स्वेन वैकुण्ठे त्वं करोसि च भूमौ भक्तविपोषाय छायारूपं त्वया कृतं मुक्तिं ज्ञानं विरक्तिं च सहकृत्वा गता भुवि। कृतादिद्वापरस्यान्तं महानन्देन संस्थिता कलौ मुक्तिः क्षयं प्राप्ता पाखण्डामयपीडिता
त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च पुत्रीकृत्य त्वयैमौ च पार्श्वे स्वस्यैव रक्षितौ उपेक्षातः कलौ मन्दौ वृद्धौ जातौ सुतौ तव तथापि चिन्तां मुञ्चत्वमुपायं चिन्तयाम्यहं कलिना सदृशः कोऽपि युगो नास्ति वरानने तस्मिन् स्वां स्थापयिष्यामि गेहे गेहे जने जने अन्यधर्मान् पुरस्कृत्य महोत्सवान् तदानां हरेर्दोषो लोके त्वां न प्रवर्तये त्वदन्विताश्च ये जीवा भविष्यन्ति कलाभिः पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं येषां चित्ते वसेत् भक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः न प्रेतो न पिशाचो वा राक्षसो वासुरोऽपि वा भक्तियुक्तं मनस्कानां स्पर्शनेन प्रभुर्भवेत् न तपोर्भिर्न वेदैश्च न ज्ञानेनापि कर्मणा हरिर्हि साध्यते भक्त्या प्रमाणं तत्र गोपिका नृणां जन्मसहस्रेण भक्तौ प्रीतिर्हि जायते कलौ भक्तिर्भक्त्या कृष्णपुरस्थितः भक्तिर्द्रोहकरा ये च ते सीदन्ति जगत्त्रये दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्दकः अलं व्रतैरलं तीर्थैरलं योगैरलं मखै अलं ज्ञानकथालापैर्भक्तिरेकैव मुक्तिदा सूत उवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य सा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत् भक्तिर्वाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचिद्विमुञ्चामि चित्ते स्थास्यामि सर्वदा कृपालुना त्वया साधो मद्बाधा ध्वंसिताक्षणात् पुत्रयोश्चेतना नास्ति ततो बोधय सुतुवाच तस्यावचः समाकर्ण कारुण्यं नारदो गतः तयोर्बोधनमारेभे कराग्रेण विमर्दयन् सुखं संयोज्य कर्णान्ते सद्मुच्चये समुच्चरन् ज्ञानप्रबुध्यतां शीघ्रं रे वैराग्यप्रबुध्यतां वेदवेदान्तघोषैश्च गीतापाठैर्मुहुर्मुहुः बोध्यमानो तदा तेन कथं चोत्थितौ बलात् नेत्रैरनवलोकन्तौ जृम्भन्तौ सालसावहौ भगवत्पलितौ प्रायः शुष्ककाष्ठ समाङ्गकौ छोच्छामौ तौ निरीक्षैव पुनः स्वापपरायणो ऋषिश्चिन्ता परो जातः किं विधेयं मयेति च अहो निद्रा कथं याते वृद्धत्वं च महत्तरं चिन्तयन्निति गोविन्दं स्मारयामास भार्गवः व्योमवाणी तदैवाभून्मारिषे खिद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः एतदर्थं तु सत्कर्म सुरर्षे त्वं समाचरः तत्ते कर्माभिधास्यन्ति साधवः साधुभूषणा सत्कर्मणि कृते तस्मिन् सनिद्रा वृद्धतानयो गमिष्यन्ति क्षणात् भक्तिः सर्वतः प्रसरिष्यति इत्याकाशवचः स्पष्टं तत्सर्वैरपि विश्रुतं नारदो विस्मयं लेभे नेदं ज्ञातम् इति ब्रुवन्नारदुवाच अनया आकाशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत् तयो क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभाषया सुतुवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं विनिष्क्रम्य पृच्छन्मार्गे मुनीश्वरान् वृत्तान्तः श्रूयते सर्वे किञ्चिन्निश्चिन्त्य नोच्यते असाध्यं केचन प्रोचुर्दुर्यज्ञेयमिति चापरे मूकीभूतास्तथान्ये तु कियन्तस्तु पलायिता हाहाकारो महानासीत्रे लोके विस्मयावह वेदवेदान्तघोषैश्च गीतापाठैर्विबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठन्त्रिकं यदा उपायो नापरोस्तीति कर्णे कर्णे जपञ्जना योगिनां नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुमितरैरिह मानुषैः एवं ऋषिगणे पृष्ठे निर्णीयोक्तं दुरासदं ततश्चिन्तातुरसोऽथ बदरीवनम् आगतः तपश्चरामि चात्रे तदर्थं कृतनिश्चय तावद्दर्श पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासानुवाच मुनिसत्तमः नारदुवाच इदानीं भूरिभाग्येन भवद्भिः सङ्गमो भवत् कुमाराब्रूतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुता पञ्चहायन संयुक्ता पूर्वेषामपि पूर्जा सदा वैकुण्ठनिलया हरिकीर्तन तत्परा लीलामृतरसोन्मत्ता कथामात्रैकजीविनः हरिः शरणमेवं हि नित्यं येषां मुखे वचः अतः कालसमादिष्टा जरायुष्मान् न बाधते येषां भ्रूभङ्गमात्रेण द्वारपालौ हरे पुरा भूमौ निपतितौ सद्यो यत्कृपातः पुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवताम्यह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरै अशरीरगिरोक्तं यत्तत् किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरं भक्तिज्ञानविरागाणां सुखमुत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमारावचुः मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि
अहो नारद धन्योऽसि विरक्तानां शिरोमणिः सदा कृष्णदासानाम् अग्रणीर्योगभास्करः त्वयि चित्रं न मन्तव्यं भक्त्यर्थम् अनुवर्तिनि घटते कृष्णदासस्य भक्ते संस्थापना सदा ऋषिभिर्बाहवो लोके पन्थानः प्रकटीकृता श्रमसाध्याश्च ते सर्वे प्रायः स्वर्गफलप्रदा वैकुण्ठसाधकः पन्था स तु गोप्यो हि वर्तते तस्योपदिष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्म तव निर्दिष्टं व्योमवाचा तु यत्पुरा तद्युच्यते स्वाद्य स्थिरचित्तः प्रसन्नधे द्रव्ययज्ञा तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च ते तु कर्मविसूचका सत्कर्मसूचको नूनं ज्ञानकर्म स्मृतो बुधये श्रीमद्भागवतालाप स तु गीतः सुखादिभिः भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् व्रजिष्यति द्वयो कष्टं सुखं भक्तेर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वने कलेर्दोषा इमे सर्वे सिंहशब्दाद्विका इव ज्ञानवैराग्यसंयुक्ता भक्तिप्रेमरसावः प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति नारदुवाच वेदवेदान्तघोषश्च गीतापाठे प्रबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठन्त्रिकं यदा श्रीमद्भागवतालापात् तत्कथं बोधमिष्यति तत्कथासु वेदार्थ श्लोके श्लोके पदे पदे चिन्तन्तु संशयं येन भवन्तो मोघदर्शन विलम्बो नात्र कर्तव्यः शरणागतो वत्सला कुमारावचु वेदोपनिषदां साराज्जाता भागवती कथा अत्युत्तमा ततो भाति पृथग्भूता फलाकृते आमूलाग्रं रसस्तिष्ठन्नास्ते न स्वाद्यते तथा यथा स भूयः संपृथग्भूतः फले विश्वं मनोहर यथा दुग्धे स्थितं सर्पेर्न स्वादायोपकल्पते पृथग्भूतं हि तद्गव्यं देवानां रसवर्धनम् इक्षूणामपि मध्यान्तं शर्करा व्याप्यतिष्ठति पृथग्भूता च सात्मिष्टा तथा भागवती कथा इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितं वेदान्तवेदसुस्नाते गीताया अपि कर्तरि परितापवती व्यासे मुह्यत्यज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुश्लोकसमन्वितं तदीयश्रवणात् सद्यो निर्बाधो बादरायणः अत्र ते विस्मयकेन यतः प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनं नारदुवाच यद्दर्शनं च विनिहन्त्यशुभानि सद्यः श्रेयस्तनोति भव दुःखदवार्दितानां निशेषशेषमुखगीतकथैकपाना प्रेमप्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्म समर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतु कृतिमोहमदान्धकार नाशं विधाय हि तदोदयते विवेकः जय जय श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये कुमार नारद संवादो नाम द्वितीयोत्सवः कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ तृतीयोत्सवः कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नारदुवाच ज्ञानयज्ञं करिष्यामि सुखशास्त्रकथोज्ज्वलं भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः कुत्र कार्यो मया यज्ञः स्थलं तद्वाच्यताम्यह महिमा सुखशास्त्रस्य वक्तव्यो वेदपारगै कियद्भिर्दिवसैर्श्राव्या श्रीमद्भागवती कथा कोभिदिस्तत्र कर्तव्यो ममेदं ब्रूतामिति कुमारावचुः शृणुनारद वक्ष्यामो विनम्राय विवेकिने गंगाद्वारसमीपे तु तटमानन्दनामकं नानाऋषिगणैर्जुष्टं देवसिद्धिन्निषेवितं नानातरुलताकिरणं नौकोमल्लवालुकं रम्यमेकान्तदेशस्थं हेमपद्मसुरसौरभं यत्समीपस्थजीवानां वैरं चेतसि न स्थितं ज्ञानयज्ञस्त्वया तत्र कर्तव्यो ह्यप्रयत्नतः अपूर्वरसरूपा च कथा तत्र भविष्यति पुरस्थं निर्बलं चैव जराजीर्णकलेवरं तद्वयं च पुरस्कृत्य भक्तिस्तत्रागमिष्यति यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजेत् कथाशब्दं समाकर्ण्य तत्रिकं तरुणायते सुतुवाच एवमुक्त्वा कुमारास्ते नारदेन समं ततः गंगातटं समाजग्मुः कथापानाय सत्वरा यदा यातास्तटं ते तु तदा कोलाहलोऽप्यभूत् भूर्लोके देवलोके च ब्रह्मलोके तथैव च श्रीभागवतपीयूषपानाय रसलम्पटा धावन्तोऽप्याययुः सर्वे प्रथमं ये च वैष्णवा भृगुर्वसिष्ठचौनश्च गौतमो मेधातिथिर्देवलदेवरातौ रामस्तथा गाधिसुतश्च साकलो मृकण्डपुत्रा त्रिजपिप्पलादा योगेश्वरो व्यासपराशरौ च छायाशुको जाजलिजहनुमुख्या सर्वेप्यमी मुनिगणा सह पुत्रशिष्या स्वस्त्रेभिराययुरतिप्रयणेन युक्ता वेदान्तानि च वेदाश्च मन्त्रास्तन्त्रासमूर्तयः दश सप्तपुराणानि शास्त्राणि तथाप्ययुः गंगाद्या सरितस्तत्र पुष्करादि सरांसि च
क्षेत्राणि च दिशः सर्वा दण्डकादिवनानि च न गादयो ययुस्तत्र देवगन्धर्वदानवा गुरुत्वात् तत्र नायातान् भृगुः सम्बोध्य चानयत दीक्षिता नारदेनाथ दत्तमासनमुत्तमं कुमारा वन्दिता सर्वैर्निषेधुः कृष्णतत्परा वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदस्थितः एकभागे ऋषिगणा तदन्यत्र दिवोकसः वेदोपनिषदोऽन्यत्र तीर्थान्यत्र स्त्रियोऽन्यतः जय शब्दो नमः शब्द शंख शब्दस्तथैव च चूडलाजा पशूनां निक्षेपः सुमहानुभूत विमानानि समारुह्य कियन्तो देवनायका कल्पवृक्ष प्रसूनैस्तान् सर्वांस्तत्र समाकिरन् सुतुवाच एवं तेष्वेकचित्तेषु श्रीमद्भागवतस्य च महात्म्यमुचिरे स्पष्टं नारदाय महात्मने कुमारावचु अथ ते वर्ण्यते स्माभिर्महिमा सुखशास्त्रजः यस्य श्रवणमात्रेण मुक्तिः करतले स्थिता सदाशिव्या श्रीमद्भागवती कथा यस्या श्रवणमात्रेण हरिश्चित्तं समाश्रयेत् ग्रन्थोष्टादशसहस्रो द्वादशस्कन्धसंहितः परीक्षित सुखसंवादः शृणु भागवतं च तत् तावत् संसारचक्रेऽस्मिन् भ्रमते ज्ञानतपुमान् यावत् करणगता नास्ति सुखशास्त्रकथाक्षणं किं सुतैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहै एकं भागवतं शास्त्रं मुक्तिदानेन गर्जति कथा भागवतस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि वस्तां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च सुखशास्त्रकथायाश्च कलां नार्हन्ति षोडशीं तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधना यावन्न भू श्रूयते सम्यक् श्रीमद्भागवतं नरे न गंगा न गया काशी पुष्करं न प्रयागकं सुखशास्त्रकथायाश्च फलेन समतां नयेत् श्लोकार्धं श्लोकपादं वा नित्यं भागवतोद्भवं पठस्व स्वमुखेनैव यदिच्छसि परां गतिं वेदादिर्वेदमाता च पौरुषं सुखमेव च त्रयी भागवतं चैव द्वादशाक्षर एव च द्वादशात्मा प्रयागश्च कालसंवत्सरात्मकः ब्राह्मणाश्चाग्निहोत्रं च सुरभिर्द्वादशी तथा तुलसी च वसंतं च पुरुषोत्तम एव च एतेषां तत्त्वतः प्राज्ञैर्न पृथग् भाव इष्यते यच्च भागवतं शास्त्रं वाचयेदर्थतो निशं जन्मकोटिकृतं पापं नश्यते नात्र संशयः श्लोकार्धं श्लोकपादं वा पठेत् भागवतं च नित्यं पुण्यं वाप्नोति राजसूयाश्वमेघयो उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैव धेनूनां सेवनं समम् अंतकाले तु येनैव श्रोते सुखशास्त्रवाग् प्रीत्या तस्यैव वैकुण्ठं गोविन्दोऽपि प्रयच्छति हेमसिंहयुतं चैतद्वैष्णवाय ददाति च कृष्णेन सह सायुज्यं स पुमान् लभते ध्रुवम् आजन्ममात्रमपि येन सठेन किञ्चित् चित्तं विधाय सुखशास्त्रकथा न पीता चाण्डालवच्च खरवद्वत् तेन नीतं मिथ्या स्वजन्म जननी जनी दुःखभाजा जीवच्छ वो निगदितः स तु पापकर्मा येन श्रुतं सुखकथा वचनं न किञ्चित् धिक्तं नरं पशुसमं भुविभाररूपम् एवं वदन्ति देवदेव समाजमुख्या दुर्लभैव कथालोके श्रीमद्भागवतोद्भवा कोटिजन्मसमुत्थेन पुण्येनैव तु लभ्यते तेन योगनिधे धीमन्तोतव्या सा प्रयत्नतः दिनानान्यमो या नास्ति सर्वदां श्रवणं मतम् इत्येन ब्रह्मचर्येण सर्वदां श्रवणं मतम् अशक्यत्वात् कलौ बोध्यो विशेषोऽत्र सुखाज्ञया मनोवृत्तिजश्चैव नियमाचरणं तथा दीक्षा कर्तुं शक्यत्वा सप्ताहश्रवणं मतं श्रद्धातः श्रवणे नित्यं माघे तावद्धेयत्फलं तत्फलं सुखदेवेन सप्ताहश्रवणे कृतं मनश्चाज्याद्रोगात् पुंसां चैवायुषश्चात् कलेर्दोषबहुत्वाच्च सप्ताहश्रवणं मतम् यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं सप्ताहश्रवणे लभेत् यज्ञात् गर्जति सप्ताहो गर्जति व्रतात् तपसो गर्जति प्रोच्चैस्तीर्थात् नित्यं हि गर्जति योगात् गर्जति सप्ताहो ध्यानात् ज्ञानाश्च गर्जति किं ब्रह्मो गर्जनं तस्य हरेरे गर्जति शौनकुवाच साश्चर्यमे तत्कथितं कथानकं ज्ञानादिधर्मान् विगणय्य साम्प्रतं निःश्रेयसे भागवतं पुराणं जातं कुतो योगविदादिसूचकं सुतुवाच यदा कृष्णो धरां त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्याप्युद्धव वाक्यमब्रवीत् उद्धव उवाच तं तु यास्यसि गोविन्द भक्तकार्यं विधाय च मच्चित्ते महती चिन्तां तां श्रुत्वा सुखमावह आगतोऽयं कलिर्घोरो भविष्यन्ति पुनः खला तत्संगेनैव सन्तोऽपि गमिष्यन्त्युग्रतान्यदा तदा भारवती भूमिर्गोरूप्येयं कथाश्रयेत् कमाश्रयेत् अन्यो न दृश्यते त्राता त्वत्तः कमललोचनः अतः सत्सु दयां कृत्वा भक्तवत्सलमाव्रज भक्तार्थं सगुणो जातो निराकारोऽपि चिन्मयः
तद्वियोगेन ते भक्ता कथं स्थास्यन्ति भूतले निर्गुणोपासने कष्टं मतः किञ्चिद्विचार्यः इत्युद्धव वचः श्रुत्वा प्रभासे चिन्तयद्धरि भक्तावलम्बनार्थाय किं विधेयं मयेति च स्वकीयं यद्भवेत् तेजस्तच्च भागवते दधात् तिरुद्धाय प्रविष्टोऽयं श्रीमद्भागवतार्णवम् तेनेयं वाङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरि सेवनात् श्रवणात् पाठात् दर्शनात् पापनाशिनी सप्ताह श्रवणं तेन सर्वेभ्योऽप्यधिकं कृतं साधनानि तिरस्कृत्य कलौ धर्मोऽयमीरितः दुःखदारिद्र्य दौर्भाग्यं पापप्रक्षालनाय च कामक्रोधजयार्थं हि कलौ धर्मोऽयमीरितः अन्यथा वैष्णवी माया देवैरपि सुदुष्टजा कथं त्याज्या भवेत् कुम्भे सत्ताहोत प्रकृतितः सूतुवाच एवं नगाः श्रवणोरुधर्मे प्रकाश्यमाने ऋषिभिः सभायाम् आश्चर्यमेकं समभूत् तदानीं तदुच्यते संसृणु शौनकत्वं भक्तिः सुतौ तौ तरुणो गृहीत्वा प्रेमैकरूपा सहसा विरासीत् श्रीकृष्ण गोविंद हरे मुरारे नाथेति नामानि मुहुर्वदन्ति तां चागतां भागवतार्थभूषां सुचारुवेषां ददृशु सदस्या कथं प्रविष्टा कथमागतेयं मध्ये मुनीनामिति तर्कयन्तः ऊचुः कुमारः वचनं तदानीं कथार्थतो निष्पतिताधुनेयम् एवं गिरः सा ससुता निशम्य सनत्कुमारं निजगादनम्रा भक्तिर्वाच भवद्भिरद्यैव कृतास्मि पुष्टा कलिप्रणष्टापि कथारसेन क्वाहं तु तिष्ठाम्यधुना ब्रुवन्तु ब्राह्मा इदं तां गिरिमुचिरेत् भक्तेषु गोविन्दस्वरूपकर्त्री प्रेमैकधर्त्री भवरोगहन्त्री सात्वं च तिष्ठस्व सुधैर्यसंश्रया निरन्तरं वैष्णवमानसानि ततोऽपि दोषा कलिजा इमे त्वां द्रष्टुं न शक्ता प्रभवोऽपि लोके एवं तदाज्ञावसरेऽपि भक्ति तदा निखन्ना हरिदासचित्ते सकलभुवनमध्ये निर्धनास्तेऽपि धन्या निवसति हृदयेषां श्रीहरेर्भक्तिरेका हररपि निजलोकं सर्वथा तो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनद्धः ब्रुमोद्यते किमधिकं महिमानमेवं ब्रह्मात्मकस्य भुवि भागवताभिधस्य यस्संश्रयान्निगदिते लभते सुभक्ता श्रोतापि कृष्णसमतामलमन्यधर्मे। जय जय श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये भक्ति कष्ट निवर्तनम नाम तृतीयोत्सवः। कृष्णाय वासुदेवाय हरे परमात्मे प्रणतक्लेशनाशाय गोविंदाय नमो नमः। अथ चतुर्थोत्सवः। सूत उवाच गोकर्णोपाख्यानम्। कृष्णाय वासुदेवाय हरे परमात्मे प्रणतक्लेशनाशाय गोविंदाय नमो नमः। अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीत्वा सा मनोहरः काञ्चीकलापरुचिरोल्लसन्मुकुटकुण्डलः त्रिभङ्गललितश्चारु कौस्तुभेन विराजितः कोटिन्मन्मथलावण्यो हरिचन्दानचर्चितः परमानन्दचिन्मूर्तेर्मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथा श्रवणार्थं ते गूढ़रूपेण संस्थिता। तदा जय जया रावो रसपुष्टिरलौकिकी चूर्णप्रसून वृष्टिश्च मुहुशङ्करवोऽप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वरा सप्ताहजन्योद्य विलोकितो मया मूढा सठाये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नृलोके ननु नास्ति किञ्चिन् चित्तस्य शोधाय कलौ पवित्रम् अघौघविध्वंसकरं तथैव कथासमानं भोजि नास्ति चान्यत् के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि विनवीनमार्गः। कुमारा ऊचुः जे मानवा पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगा क्रोधाग्निदग्धा कुटिलाश्च कामिन सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीना पितृमातृदूषका तृष्णाकुलाश्चाश्रमधर्मवर्जिता येदाम्बिका मत्सरिणोऽपि हिंसका सप्ताहयज्ञेन कलौ पुनन्ति ते
पंचोग्रपापाच्छलछद्मकारिणः क्रूरा पिशाचा इव निर्दयाश्चये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति सठाहठेन ये परस्वपुष्टा मलिना दुराशया सप्ताहयज्ञेन कलौ पुनन्ति ते। अत्र ते कीर्तयिष्यामः इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते। तुंगभद्रा तटे पूर्वम् अभूत् पत्तनमुत्तमं यत्र वर्णा स्वधर्मेण सत्यसत्कर्म तत्परा आत्मदेवः पुरे तस्मिन् सर्वेश विशारदः सर्वतस्मार्थे सुनिष्णातो द्वितीय यो भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया धुन्धुली स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तारता क्रूरा प्रायशो बहुजल्पिका सूरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसतो प्रेम्णा दम्पत्यो रममाणयो अर्था कामास्तयोरासन्न सुखाय गृहादिकं पश्चात धर्मा समारब्धास्ताभ्यां संतान हेतवे गोभूहिरण्यवासांसि दीनेभ्यो यच्छतः सदा धनार्धं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरोभृशम् एकदा सद्विजो दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने तृषितो जातस्तडागं समुपेयिवान् पीत्वा जलं निखन्नस्तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तन्तो विप्रो यातस्तदन्ति नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरः यतिर्वाच कथं रोदिषि विप्रत्वं का ते चिन्ता बलीयसि वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं। ब्राह्मणुवाच किं ब्रवीमि ऋषे दुःखं पूर्वपापेन सञ्चितं मदीयाः पूर्वजास्तोऽयं कवोषमुपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या देवा द्विजातयः प्रजा दुःखेन शून्योऽहं प्राणांस्त्यक्तुं मिहागतः दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं चानपत्यस्य दिक्कुलं सन्ततिर्विना पाल्यते या मया धेनु सा वन्ध्या सर्वथा भवेत् यो मयारोपितो वृक्षः सोऽपि वन्ध्यत्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्यानपस्तस्य किमतो जीवितेन मे इत्युक्त्वा स्वारुरोधोच्चैत् तत्पार्श्वं दुःखपीडितः तदा तस्य यतेश्चित्ते करुणाभूद्गरीयसी तद्भालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यतिः पश्चात् द्विप्रमुचे सविस्तरं यतिर्वाच मुञ्चाज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाद्य त्यज संसारवासनां शृणु विप्रं मया तिद्य प्रारब्धं तु विलोकितं सप्तजन्मावधेत् तव पुत्रो नैव च सन्तते सगरो दुःखम् अवापाङ्गः पुरा तथा रे मुञ्चाद्य कुटुम्बाशां सन्न्यासे सर्वथा सुखं। ब्राह्मणवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चित्यज्याम्यहं प्राणान् त्वदग्रे शोकमूर्छितः पुत्रादिसुखैनोऽयं सन्न्यासः शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्र समन्वितः इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः चित्रकेतुर्गतः कष्टं विधिलेखं विमार्जनात् न यास्यसि सुखं पुत्राद्यथा दैव हतोद्यमः अतो हठेन युक्तोऽसि ह्यर्थिनं किं वदाम्यहम्। तस्याग्रहं समालोक्य फलमेकं सदत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दया सद्दानम् एकं भक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं तेन पुत्रोति निर्मलः एवमुक्त्वा यो योगी विप्रस्तु गृहमागतः पत्न्या पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटिलात् तस्य सख्यग्रे च रुरोधः अहो चिन्तामुत्पन्नां फलं चाहं न भक्षये फलभक्षेण गर्भः स्यात् गर्भेणोदरविधृता स्वल्पभक्षं ततो शक्तिर्गृहकार्यं कथं भवेत् दैवात् घाटे व्रजेत् ग्रामे पलायेत् गर्भिणी कथं सुखवन्निवसेत् गर्भस्थं कुक्षे कथमुत्सृजेत् तिर्यक्चेदा गतो गर्भस्तदा मे मरणं भवेत् प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे मन्दायां मयि सर्वस्वं ननन्दा संहरेत् तदा सत्यशौचादिनियमो दुराराध्य सदृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते बन्ध्या वा विधवा नारी सुखिनी चेति मे मतिः एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्या पृष्टं फलं भक्तुं चेति तयेरितम् एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्या पृष्टं फलं भुक्तं चेति तयेरितम् एकदा भगिनी तस्यात् तद्गृहं स्वेच्छया गता तदग्रे कथितं सर्वं चिन्तेयं महती मे दुर्बला तेन दुःखेन ह्यनुजे करवाणि किं सा ब्रवीन् मम गर्भोऽस्ति तं दास्यामि प्रसूतितः
तावत्कालं सगर्भेव गुप्ता तिष्ठ गृहे सुखं वित्तं त्वं मत्पतेर्यच्छ स ते दास्यति बालकं खाण्मासिको मृतो बाल इति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलमर्पयध्येन्वै तं परीक्षार्थं तु साम्प्रतं तत्तदा चरितं सर्वं तथैव स्त्री स्वभावतः अथ कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुन्धुली ददौ तया च कथितं भर्ते प्रसूतः सुखमर्भकः लोकस्य सुखमुत्पन्नम् आत्मदेव प्रचोदयात् ददौ दानं द्विजातिभ्यो जातकर्म विधाय च गीतवादित्र घोषो भूत् तद्वारे मङ्गलं बहु भर्तुरग्रे ब्रवीद्वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुग्धा कथं पुष्पाणि बालकं मत्स्वश्च प्रसूताया मृतो बालस्तु वर्तते तामाकार्यं गृहे रक्ष सा तेर्भं पोषयिष्यति पतिनां तत्कृतं सर्वं पुत्ररक्षण हेतवे पुत्रस्य धुन्धकारीति नाम मात्रा प्रतिष्ठितं त्रिमासे निर्गते चाथ साधेनु शुवेर्भकं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमादधे मत्वाश्चर्यं जना सर्वे दिदृक्षार्थं समागता भाग्योदयोधुना जात आत्मदेवस्य पश्यत धेन्वा बालप्रसूतस्तु देवरूपी कौतुकं न ज्ञातं तद्रहस्यं तु केनापि विधियोगतः गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् कियत्कालेन तौ जातो तरुणो तनया उभौ गोकर्णः पण्डितो ज्ञानी धुन्धकारी महाखलः स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः दुष्परिग्रहकर्ता च स्वहस्तेन भोजनं चौरः सर्वजनद्वेषी परवेश्मप्रदीपकः लालनायार्भकान् धृत्वा सद्यः कूपे न्यपातयत हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्तः स्वसङ्गतः तेन विश्याकुसङ्गेन पित्रं वित्तं तु नाशितम् एकदा पितरोत्ताड्य पात्राणि स्वयमाहरत तत्पिता कृपणः प्रोच्चैर्धनहीनो रुरोधः बन्ध्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणान् त्यजामि दुःखेन हा कष्टं मम संस्थितं तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असारः खलु संसारो दुःखरूपी विमोहकः सुतः कस्य धनं कस्य स्नेहवाञ्जल ते निशं न चन्द्रस्य सुखं किंचिन सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गतिः निपतिच्छति देहोऽयं सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत् किं कर्तव्यं वनं वने तात त्वं तत्त्वं वत् सविस्तरम् अन्धकूपे स्नेहपाशे बद्ध पङ्गुरहं सठ कर्मणा पतितो नूनं मामुद्धर दयानिधे गोकर्णुवाच देहे स्थिमांसरुधिरेऽभिमतिं त्यजत्वं जायासुतादिषु सदा ममतां विमुञ्च पश्यामि सं जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भवभक्तिनिष्ठ धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधु पुरुषान् जहि कामतृष्णाम् अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा सेवा कथारसमहो नितरां पिबत्वम् एवं सुतोक्तिवशतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गत खष्टिवर्षः युक्तो हरेरनुदिनं परिचर्ययासौ श्रीकृष्णमापि नियतं दशमस्य पाठात् जय जय श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये विप्रमोक्षो नाम चतुर्थोत्सवः कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो। अथ पंचमोत्सवः कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सुतुवाच पितर्युपरते तेन जननी ताडिताभृशं क्ववित्तं तिष्ठति ब्रूहि हनिष्ये लत्तया न चेत् इति तद्वाक्यसन्त्रायान् जनन्या पुत्रदुःखतः कूपे पातः कुतो रात्रौ तेन सा निधनं गता। गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः धुन्धकारी गृहस्तिष्ठत् पञ्चपण्यवधूभृतः अत्युग्रकर्मकर्ता च तत्पोषण विमूढधिः एकदा कुलटास्तास्तु भूषणान्यविलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन् यतस्ततश्च संहृत्य वित्तं भीष्म पुनर्गतः ताभ्यो यत्सत्सु वस्त्राणि भूषणानि कियन्ति च बहुवित्तं चयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चर्यं करोत्यसौ नित्यं मतो राजा गृहीष्यति वित्तं हत्वा पुनश्चैनं मारिष्यति निश्चितम् अतोऽर्थगुप्तये गूढम् अस्माभिः किं न हन्यते निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित् इति ता निश्चयं कृत्वा सुप्तं सम्बध्य रश्मिभिः पाशं कण्ठे निधायास्य तन्मृत्युमुपचक्रमुः त्वरितं न ममारासो चिन्तायुक्तास्तदा भवन्
तत्पांगार समूहांश तन्मुखे विचिक्षिपुः अग्निज्वालाति दुःखेन व्याकुलो निधनं गतः तं देहं चुर्गते प्रायः साहसिका स्त्रियः न ज्ञातं तद्रहस्यं तु केनापीदं तथैव च लोकैः पृष्टा वदन्ति स्म दूरं जातप्रियो हि नः आगमिष्यति वर्षेऽस्मिन् वित्तलोभविकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेद्बुधः विश्वास्ये यः स्थितो मूढः सद्दुःखैः परिभूयते सुधामयं वचो यासां कामिनां रसवर्धनं हृदयं क्षुरधाराभं प्रियः को नाम योषितां संहृत्य वित्तं ता जाता कुलटा बहुभर्तृका धुन्धकारी बभूवाथ महान् प्रेतः कुकर्मतः वात्यारोपधरो नित्यं धावन् दश दिशोऽन्तरं सीता तप परिक्लिष्टो निराहारः पिपासितः न लेभे शरणं क्वापि हा दैवेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकाद्बुध्यत अनाथं तं विदित्वैव गयाश्राद्धमचीकरत यस्मिन् तीर्थे तु संयाति तत्र श्राद्धमवर्तयत एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयवान् रात्रौ श्रीगृहाङ्गणे स्वप्तुम् आगतो लक्षितः परे तत्र सुप्तं सविज्ञाय धुन्धकारी स्वबान्धवं निशीथे दर्शयामास महारुद्रतरं वपुः सकृन्मेष सकृन्धस्तिः सकृञ्च महिषोऽभवत् सकृन्निन्द्रः सकृञ्चाग्निः पुनश्च पुरुषोऽभवत् वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चित्याथ तमब्रवीत् गोकर्णवात् कस्त्वमुग्रतरो रात्रौ कुतो जातो दिशामि मां किं वा प्रेतः पिशाचो वा राक्षसोऽसीति संशनः श्रुत्वाच एवं पृष्ठस्तदा तेन रुरोदोच्चै पुनः पुनः अशक्तो वचनोच्चारे संज्ञामात्रं चकारः ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदैर्यत तत्से कहत् पापोऽसौ प्रवक्तुमुपचक्रमे प्रेत उवाच अहं भ्राता तदीयोऽस्मि धुन्धकारीति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्यां मे महाज्ञाने विवर्तिनः लोकानां हिंसकः सोऽहं श्रेभिर्दुःखेन मारितः अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहं वाताहारेण जीवामि दैवाधीनफलोदयात् अहो बन्धो कृपासिन्धो भ्रातुर्माशु मोचयः अहो बन्धो कृपासिन्धो भ्रातर्मामाशु मोचयः गोकर्णो वचनं श्रुत्वा तस्मै वाक्यं मथाब्रवीत् गोकर्णुवाच त्वदर्थं तु गयापिण्डो मया दत्तो विधानतः तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत् गयाश्राद्धान्न मुक्तिश्चेदुपायो न परिस्त्विह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरं प्रेत उवाच गयाश्राद्ध सतेनापि मुक्तिर्मे न भविष्यति उपायम् अपरं किञ्चित्त्वं विचारय साम्प्रतम् इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः शतश्राद्धर्न मुक्तेश्चेद्दसाध्यं मोचनं तव इदानीं तु निजं स्थानं मातिष्ठ प्रेतनिर्भयः त्वन्मुक्तिसाधकं किञ्चिदाचरिष्ये विचार्य च धुन्धकारी निजस्थानं तेनादिष्ट ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं तदध्यगात् प्रातस्तस्मागतं दृष्ट्वा लोकाप्रीत्या समागता तत्सर्वं कथं तेन यज्जातं च तथा यथा निशि विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिनैव ते पश्यन्तः शास्त्रसञ्चयान् ततः सर्वे सूर्यवाक्यं तन्मुक्तौ स्थापितं परं गोकर्णः स्तम्भनं चक्रे सूर्यवेगस्य वै तदा तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकं तच्छ्रुत्वा दूरतः सूर्यः स्फुटमित्यभाषतः श्रीमद्भागवतान्मुक्तेः सप्ताहं वाचनं कुरु इति सूर्यवचः सर्वैर्धर्मरूपं तु विश्रुतं सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्विदं गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामाज्जनाययुः खड्वन्ध वृद्धमन्दाश्च तेऽपि पापक्षयाय वै समाजस्तु महान् जातो देवविस्मयकारकः यदैवासनमास्थाय गोकर्णो कथयत् कथां सप्रेतोऽपि तदा यात स्थानं प्रविश्यन्नितस्ततः सप्तग्रन्थे युतं तत्र पश्यत्कीचकमुच्छ्रितं तन्मूलच्छिद्रमाविश्य श्रवणार्थं स्थितो ह्यसौ वातरूपे स्थितिं कर्तुम् अशक्तो वंशमाविशत वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टम् आख्यानं धेनुजो करोत् दिनान्ते रक्षिता गाथा तदा चित्रं बभूवः वंशैकग्रन्थिभेदोऽभूत् शब्दं पश्यतां सतां द्वितीयोऽनि तथा सायं द्वितीयग्रन्थिविभेदनं तृतीयनि तथा सायं तृतीयग्रन्थे भेदनम् एवं सप्तदिनश्चैव सप्तग्रन्थिविभेदनं कृत्वा सद्वादशस्कन्धः श्रवणात् प्रेततां जहौ दिव्यरूपधरो जातस्तुलसीदाममण्डितः पीतवासा घनश्यामो मुकुटिकुण्डलान्वितः नाम भ्रातरं सद्यो गोकर्णम् इति चाब्रवीत् त्वयाहं मोचितो बन्धो कृपया प्रेतकश्मलात् धन्याभागे
भागवती वार्ता प्रेतपीडा विनाशिनी सप्ताहोऽपि तथा धन्यः कृष्णलोकफलप्रदः कम्पन्ते सर्वपापानि सप्ताह श्रवणे स्थिते अस्माकं प्रलयं सद्यः कथा चेयं करिष्यते आर्द्रं शुष्कं लघुस्थूलं वाङ्मनः कर्मभिकृतं श्रवणं विदेहत् पापं पावकः समिधो यथा अस्मिन् वै भारते वर्षे सूरभिर्देव संसदे कथा अकथाश्राविणां पुंसां निष्फलं जन्म कीर्तितम् किं मोहतो रक्षितेन सपुष्टेन बलीयसा अध्रुवेण शरीरेण सुखशास्त्रकथां विना अस्थिस्तंभं स्नायुद्बद्धं मांसशोणितलेपितं चर्मावनध्वं दुर्गन्धं पात्रं मूत्रपुरीशयो जराशोकविपाकार्तं रोगमन्दिरमातुरं दुष्पूरं दुर्धरं दुष्टं सन्दोषं क्षणभङ्गुरं कृमिविड्भस्मसंज्ञान्तं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतोऽयं साधयन्निः यत्प्रातः संकृतं चान्नं सायं तच्च विनश्यते तदीयरससंपुष्टे काये का नाम नित्यता सप्ताहश्रवणाल्लोके प्राप्यते निकटे हरि अतो दोषन्निर्वृत्त्यर्थं मे तद्देव हि साधनं बुद्बुदायुतो येषु मशकायव जन्तुषु जायन्ते मरणायैव कथाश्रवणवर्जिता जडस्य सुखवंशस्य यत्र ग्रन्थे विभेदनं चित्रं किमु तदा चित्तं ग्रन्थिभेदः कथाश्रवात् भिद्यते हृदयग्रन्थे छिन्द्यन्ते सर्वसंशया क्षीयन्ते चास्य कर्माणि सप्ताह श्रवणे कृते संसारकर्दमालेप प्रच्छालन पटीयसी कथातीर्थे स्थिते चित्ते मुक्तिरेव बुधय स्मृता एवं ब्रुवति वै तस्मिन् विमानमागमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुर दीप्तिमण्डलं सर्वेषां पश्यतां भेजे विमानं धुन्धुलीसुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः गोकर्णुवाच अत्रैव बहवो सन्ति श्रोतारो मम निर्मला आनीतानि विमानानि न तेषां युगपत् कुतः श्रवणं संभागेन सर्वेषां हि दृश्यते फलभेदः कुतो जातः प्रब्रुवन्तु हरिप्रिया हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वैर्न तथा मननं कृतं फलभेदस्ततो जातो भजनादपि मानदः सप्तरात्रमुपोष्येव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्थिरचित्ते कृतं भृशम् अदृढं च हतं ज्ञानं प्रमादेन हतं श्रुतं संदिग्धो हि हतो मन्त्रो व्यग्रचित्तो हतो जपः अवश्नो हतो देशो हतं श्राद्धमपात्रकं हतमश्रोत्रिये दानम् अनाचारं हतं कुलं विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोष जयच्चैव कथायां निश्चलामति एवमादिकृतं चेत् स्यात् तदा वै श्रवणे फलं पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसति ध्रुवं गोकर्णं तव गोविन्दो गोलोकं दास्यति स्वयं एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तना श्रावणे मासि गोकर्णः कथामुचे तथा पुनः सत्रात्रवतीं श्रूय श्रावणं तय कृतं पुनः कथासमाप्तो यज्जातं श्रूयतां तच्च नारद विमाने सह भक्तैश्च हरिराविर्बभूवः जय शब्दा नमः शब्दास्तत्रासन् भवस्तदा पाञ्चजन्यध्वनिं चक्रे हर्षात् तत्र स्वयं हरि गोकर्णं तु समालिङ्ग्या अकरोत् सदृशं हरि श्रोत्रिन्नन्यान् घनश्यामान् पीतकौसेयवासस किरीटिनः कुण्डलिनस्तथा चक्रे हरिः क्षणात् तद्ग्रामे ये स्थिता जीवा आश्वश्चाण्डालजातयः विमाने स्थापितोस्तेऽपि गोकर्णकृपया तदा प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालो गोलोकं गोपोल्लघं कथाश्रवणतः प्रीतो निर्ययो भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण संगता तथा कृष्णेन ते नीता गोलोकं योगी दुर्लभं यत्र सूर्यस्य सोमस्य सिद्धीनां न गतिः कदा तं लोकं हि गतास्ते तु श्रीमद्भागवतश्रवात् ब्रुमोऽत्र ते किं फलवृन्दमुज्ज्वलं सप्ताहयज्ञेन कथा सुसञ्चितं कर्णेन गोकर्णकथाक्षरो ये पीतश्च ते गर्भगतान् भूयः वाताम्बुपर्णा सनदेहशोषणे स्तपोभिरुग्रैश्चिरकालसञ्चितै योगैश्च संयान्ति न तां गतिं वै सप्ताहगाथाश्रवणेन यान्त्याम् इतिहासम् इमं पुण्यं साण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानंद परिप्लुतः आख्यानमे तत्परमं पवित्रं श्रुतं सकृद्वैविदधेदघौघं श्राद्धे प्रयुक्तं पितृतृप्तिं वामहे नित्यं सुपाठादनु नरभवं च नित्यं सुपाठाद पुनर्भवं च जय श्रीमद्
पद्म पुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये गोकर्ण मोक्ष वर्णन नाम पंचमोत्सव। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। अथ खष्टोत्सव। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। कुमारावचो अत्यते संप्रोक्षामि सप्ताहश्रवणो विधिं सहायैर्वसुभिर्यश्चैव प्राय साध्यो विधि स्मृतः दैवज्ञं तु समाहूय मुहूर्तं पृच्छ यत्नतः विवाहे यादृशं वित्तं तादृशं परिकल्पयेत्। नमस्य आश्विनोर्जौ च मार्गशीर्षं शुचिर्नभा एते मासा कथारम्भे श्रोतृभ्यां मोक्षसूचका। मासानां विप्रहेयानि तानि त्याजानि सर्वथा सहायाश्चेतरे तत्र कर्तव्यासोद्यमाशये देशे देशे तथा सेयं वार्तापृशा प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यं कुटुम्बिभिः दूरे रहरि कथा केचित् दूरे याच्चाच्युत कीर्तन श्रेयशूद्रादयो ये च तेषां बुद्धिः यतो भवेत्। देशे देशे विरक्ता ये वैष्णवा कीर्तनोत्सुका तेष्वेव पत्रं प्रेष्यं च तल्लेखनमितेरेतं सतां समाजो भविता सप्तरात्रं सुदुर्लभ अपूर्वरसरूपैवं कथा चात्र भविष्यति। श्रीभागवत पीयूषपानाय रसलम्पटा भवन्तश्च तथा शीघ्रं आयात प्रेम तत्परा नावकाश कदाचिच्चेन् दिनमात्रं तथापितो सर्वथा गमनं कार्यं क्षणोत्तरैव सुदुर्लभा। एवमाकारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत्। तीर्थे वापि वने वापि गृहे वा श्रवणं मतं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलं शोधनं मार्जनं भूमिर्लेपनं धातुमण्डनं गृहोपस्करणम् उद्धृत्य गृहकोणे निवेशयेत्। अर्वाक्पश्चाहतो यत्नान् दास्तीर्णानि प्रमेलयेत्। कर्तव्यो मण्डपः प्रोच्चये कदलीखण्डमण्डितः फलपुष्पदलैर्विश्ववेतानेन विराजितः चतुर्दिक्षु ध्वजारोपो बहुसम्पद्विजराजितः ऊर्ध्वं सप्तैव लोकाश्च कल्पनीया सविस्तरं तेषु विप्रा विरक्ताश्च स्थापनीया प्रबोध्य च पूर्वं तेषामासनानि कर्तव्यानि यथोत्तरं वक्तुश्चापि तदा दिव्यम् आसनं परिकल्पयेत्। उदन्मुखो भवेद्वक्ता श्रोता वै प्राङ्मुखस्तदा प्राङ्मुखश्चेत् भवेद्वक्ता श्रोता चोदन्मुखस्तदा अथवा पूर्वदिग्गेया पूज्य पूजक मध्यतः श्रोत्रेणामागमे प्रोक्तादेशकालादिको विधये विरक्तो वैष्णव विप्रो वेदशास्त्र विशुद्धकृत दृष्टान्त कुशलो धीरो वक्ता कार्योति निःस्पृह अनेक धर्म विभ्रान्ताश्रयणापाखण्डवादिनः शुकशास्त्र कथोच्चारे त्याजास्ते यदि पंडिता वक्तो पार्श्वे सहायार्थं मन्यः स्थाप्यस्तथाविधः पंडितः संशयच्छेता लोकबोधन तत्परः वक्ता शौरं प्रकर्तव्यं दिना दर्वाव्रताप्तये अरुणोदये सौ निर्वृत्य शौचं स्नानं समाचरेत्। नित्यं संक्षेपतः कृत्वा सन्ध्याद्यं स्वं प्रयत्नतः कथा विघ्न विघाताय गणनाथं प्रपूजयेत्। पितॄन् सन्तर्प्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत्। मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिस्तथा कृष्णमुद्दिश्य मन्त्रेण चरेत् पूजा विधिं क्रमात् प्रदक्षिण नमस्कारान् पूजान्ते स्तुतिमाचरेत्। संसारसागरे मग्नं दीनं मा करुणानिधे कर्ममोह गृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीप समन्विता ततस्तु श्रीफलं धृत्वा नमस्कारं समाचरेत्। स्तुते प्रसन्नचित्तेन कर्तव्या केवलं तदा श्रीमद्भागवताख्योऽयं प्रत्यक्ष कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव। एवं दीनवचः प्रोच्य वक्तारं चाथ पूजयेत्। सम्भूष्य वस्त्रभूषाभिः पूजान्ते तं च संस्तवेत्। सुखरूप प्रबोधज्ञ सर्वशास्त्र विशारदः एतत् कथा प्रकाशेन मद्ज्ञानं विनाशः तदग्रे नियमः पश्चात् कर्तव्यः श्रेयसे मुदा सत्रात्रं यथाशक्त्या धारणीयः स एव हि वर्णं पंचविप्राणां कथाभंग निवृत्तये कर्तव्यं तैर्हरिर्जाप्यं द्वादशाक्षरविद्यया ब्राह्मणान् वैष्णवांश्चान्यांस्तथा कीर्तनकारिणः नत्वा सम्पूज्य दत्ताज्ञः स्वयमासनमाविशेत्। लोकवित्तधनागार पुत्रचिन्तां व्युदस्य च कथाचित्तः शुद्धमतिः स लभेत् फलमुत्तमम्। आसूर्योदयमारभ्य सार्धत्रिप्रहरान्तकं वाचनीया कथा सम्यक् धीरकण्ठ सुधीमता। कथा विराम कर्तव्यो मध्याह्ने घटिकाद्वयं तत्कथासु कार्यं वै कीर्तनं वैष्णवे तथा मलमूत्र जयार्थं हि लघ्वाहार सुखावह भविष्यान्नेन कर्तव्यो हेकवारं कथार्थिना उपोष्य सत्रात्रं वै शक्तिच्छ्रे शृणुयात् तथा घृतपानं पयपानं कृत्वा वै शृणुयात् सुखं फलाहारेण वा भाव्यम् एकं भुक्तेन वा पुनः सुखसाध्यं भवत्यद्यो कर्तव्यं श्रवणात् तत् भोजनं तु ब्रह्मण्य कथा श्रवणकारकं नोपवासो वरप्रोक्त कथा विघ्न करो यदि सप्ताहवृत्नां पुंसान्यम् आशृणु नारद विष्णुदीक्षां विहीनानां नाधिकार
कथाश्रवे ब्रह्मचर्यं मधुसुप्तिः पत्रावल्यां च भोजनं कथा समाप्तौ भुक्तिं च कुर्यात् नित्यं कथाव्रते द्विदलं मधुतैलं च गरिष्ठानं तथैव च भावदुष्टं पर्युषितं जया नित्यं कथाव्रते कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूरे च कथाव्रते वैदवैष्णव विप्राणां गुरुगोव्रतीनां तथा श्रीराजं महतां निन्दां वर्जयेद्यत् कथाव्रते रजस्वलान्त्यजम्लेक्षपति व्रता रजस्वलान्त्यजं लेक्षपति तब्रात्यैकस्तथा द्विजद्विवेदवाहेश्च न वदेद्य कथाप्रति सत्यं शौचं दयां मौनं मार्जवं विनयं तथा उदारमानसं तद्वै देवं कुर्यात् कथाप्रति दरिद्रस्य क्षयरोगी निर्भाग्य पापकर्मवान् अनपत्यो मोक्षकाम श्रेणुया च कथां माम् अपुष्पाका वन्ध्या च वन्ध्या च मृतार्भका स्नग्धर्गर्भा च नारी तथा तया श्राव्या प्रयत्नतः एतेषु विघ्ना श्राव्ये तदक्षयतरं भवेत् अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा एवं कृत्वा व्रतविधिम् उद्यापनं यथाचरेत् जन्माष्टमी व्रतमिव कर्तव्यं फलकाङ्क्षिभिः किञ्चनेषु भक्तेषु प्रायो नोद्यापनाग्रह श्रवणेनैव पूतास्ते निष्कामा वैष्णवायतः एवं नगाः यज्ञेऽस्मिन् समाप्ते श्रोतृभिस्तदा पुस्तकस्य च वक्तुश्च पूजां कार्यातिभक्तितः प्रसाद तुलसीमाला श्रोतृभ्याश्च दीयताम् मृदङ्गताललितं कर्तव्यं कीर्तनं ततः जयशब्दं शब्दं शङ्खशब्दं चकारेत् विप्रभ्यो याचकेभ्यश्च वित्तमन्नं च दीयतां विरक्तश्चेत् भवेत् श्रोता गीतावाचा परेहनि गृहस्थश्चेत् तदा होमः कर्तव्य कर्मशान्तये प्रतिश्लोकं तु जुहुयाद्विधिना दशमस्य च पायसं मधुसर्पिश्च तिलान्नादिकसंयुतम् अथवा मौनं कुर्यात् गायत्रा सुसमाहितः तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः होमो शक्तो बुधो होम्यं दद्यात् तत्फलसिद्धये नानाच्छिद्रनिरोधार्थं न्यूनताधिकतानयो दोषयो प्रशमार्थं च पठेन्नाम सहस्रकं तेन स्यात् सत्फलं सर्वं नास्त्यस्मादधिकं यतः द्वादश ब्राह्मणान् पञ्चाभोजेन् मधुपायसे दध्यात् सुवर्णं धेनुं च व्रतपूर्णं त्वहेतवे शकफलत्रयमितं स्वर्णसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरम् संपूज्यावाह नाद्यैस्तदुपचारे सदक्षिणं वस्त्रभूषण गंधादे पूजिताय यतात्मने आचार्याय सुधीर्दत्वा मुक्तः स्यात् भवबन्धने एवं कृते विधाने च सर्वपाप निवारिणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामार्थ मोक्षाणं साधनं स्यान्न संशयः कुमारा उचुः इति ते कथं सर्वं किं भूय श्रोतुमिच्छसि श्रीमद्भागवतानैव भुक्तिमुक्ति करे स्थिते सुतुवाच इत्युक्ताते महात्मनः प्रोचुर्भागवती कथां सर्वपापहरां पुण्यां भुक्तिमुक्तिप्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनां यथाविधे ततो देवं तुष्टुव पुरुषोत्तमं तदन्ते ज्ञानवैराग्यं भक्तीनां पुष्टापा तारुण्यं परमं चाभूत् सर्वभूतमनोहरं नारदस्य कृतार्थोभूत् सिद्धे स्वीये मनोर्थे पुलकीकृत सर्वाङ्ग परमानन्द संभृतः एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेमगद्गदया वाचा तानुवाच कृताञ्जलिः नारदुवाच धन्योऽस्म्यनुगृहीतोऽस्मि भवद्भिः करुणापरे अद्य मे भगवान् लब्धः सर्वपापहरो हरे शरणं सर्वधर्मेभ्यो वरं मन्ये तपोधना वैकुण्ठस्थो यतः कृष्ण श्रवणाद्यस्य लभ्यते सुतवाच एवं ब्रूयेति वै तत्र नारदो वैष्णवोत्तमे परिभ्रमन् समाजात शुको योगेश्वरस्तदा तत्राययो खोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमा कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्या परमोरुतेजसं सद्यः समुत्थाय ददुर्महासनं प्रीत्यासुरर्षिस्तमपूजयत् सुखं स्थितो दवत्संसृणुतामलां गिरिं श्रीसुकवाच निगम कल्पतरोर्गलितं फलं सुखमुखादमृततरो संयुतं पिबत भागवतं रसमालयं मुहुरो रसिका भुवि भावुका धर्मः प्रोज्झितकैतवोत्र परमो निर्मत्सराणां सतां विद्यः वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतभिः शुश्रूषभिस्तत्क्षणात् श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानान्दनं यस्मिन् पारमहंस्यमेव ममलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्य विष्कृतं तत्क्षणं प्रपठन् विचारणपरो भक्त्या विमुच्चिन्नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययं रसः अतः पिबन्तु सद्भाग्या मां मुञ्चत करहिचित सुतुवाच एवं ब्रुवाणे सति बादरायणो मध्ये सभायां हरिरः विरासेत् प्रह्लादबल्युद्धव फाल्गुनादिभिः वृत्तः सुरर्षिस्तमपूजयच्चितान् दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रिरे कीर्तनमग्रतस्तदा
भो भवान्या कमलासनस्तु तत्रागमत्कीर्तन दर्शनाय प्रह्लादस्तालधारी तरलगतितया चुद्धव कंसधारी वीणाधारी सुरर्षि स्वरकुशलतया राजकर्तो कर्तार्जुनोऽभूत् इंद्रो वादिन् मृदंगम जय जय शुक्रा कीर्तने ते कुमारा यत्राग्रे भाववक्ता सरसरचनया व्यासपुत्रो बभूव ननर्तमध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवत्सु तेजसाम् अलौकिकं कीर्तनमेतदीक्ष हरिप्रसन्नोऽपि वचो ब्रवीत् तत् मतो वरं भावभृतात् वृणुध्वं प्रीतकथा कीर्तनतोऽस्मि साम्प्रतं श्रुत्वेति तद्वाक्यमतिप्रसन्ना प्रेमार्धचित्ता हरिमुचिरेते नगागाथासु च सर्वभक्तैर्रेविस्त्वया भाव्यमिति प्रयत्नात् मनोरथोऽयं परिपूरणीय तथेति चुक्त्वान्तरधीयताच्युतः ततोन्नमत्तच्चरणेषु नारद तथा शुकादीनपि तापसंश्च अथ प्रहिष्टा परिनष्टमोहा सर्वे योऽपीतकथामृतास्ते भक्तिस्तुताभ्यां सरक्षिता सा शास्त्रे स्वकीयेऽपि तथा सुखेन अतो हरिर्भागवतस्य सेवना चित्तं समायाति वैष्णवानां दारिद्र्य दुःखज्वरदाहितानां मायापिशाची परिमर्दितानां संसार सिन्धौ परिपातितानां क्षेमाय वै भागवतं प्रगर्जति। शौनकुवाच शुकेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरसये कदा ब्राह्मणे छिन्धे मे संशयं त्विमं सुतुवाच आकृष्ण निर्गमात्रिंशद्वर्षाधिकगते कलौ नवमीतो नभस्ये च कथारम्भं सुकोऽकरोत् परिच्छिन्नतान्ते च कलौ वर्षशतद्वये शुचे सुधौ नवम्यां च धेनुजो कथयत् कथां तस्मादपि कलौ प्राप्ते 63 वर्षगते सति उचूरुर्जे स्थिते पक्षे नवम्यां ब्राह्मणस्तुता इत्येतत्ते समाख्यातं यत्पृष्टोऽयं त्वया नघ कलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्ये कहेतुमिह भक्तिविलासकारी सन्तः कथान्नकमिदं पिबतादरेण लोके हि तीर्थपरिशीलनसेवया किं स्वपुरुषमपि वीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहर भगवत्कथा सुमत्तान् प्रभुरहमन्यनृणां न वैष्णवानाम् असारे संसारे विषय विसङ्गाकुलधियः क्षणार्धं क्षेमार्थं पिबत सुखगाथा तुलसुधां किमर्थं व्यर्थं भो व्रजत कुपथे कुत्सित कथे परीक्षित साक्षी शृण्व यच्छ्रवणगत युक्त मुक्तस्थितकथने किमर्थं व्यर्थं भो व्रजत कुपथे कुत्सित कथे परीक्षित साक्षी यच्छ्रवणगतः मुक्त्युक्तिकथने रसप्रवासंस्थेन श्रीशुके नेरिता कथा कंठे संबध्यते येन स वैकुंठ प्रभुर्भवेत् इति च परम गुह्यं सर्वसिद्धान्तसिद्धिं सपदि न गदितं ते शास्त्रपुञ्जं विलोक्य जगति सुखकथा तो निर्मलं नास्ति किञ्चिन् पिब परसुख हेतोर्द्वादशस्कन्धसारम् एतां यो नियतया शृणोति भक्त्या यश्चैनां कथयति शुद्ध वैष्णवाग्रे तौ सम्यक् विधिकरणात् फलं लभेते यथार्थ्यान्न हि भुवने किमप्यसाध्यं। जय जय श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये श्रवण विधि कथनम नाम खष्टोत्सव समाप्तम् इदं श्रीमद्भागवत महात्म्यं हरि ओं तत्सत् कृष्णाय।